नमो नमः। संस्कृत भारती पत्र द्वारा संस्कृत शिक्षणं योजना चतुर्थी परीक्षा कोविदः पाठ्यपुस्तकम्। वयं सुभाषितानि पठामः। अहं प्रथमम् एकैकं चरणं गायामि। भवन्तः अनुगायन्तु। तदनन्तरम् अहं पूर्णं श्लोकं गायामि। भवन्तः अनुगायन्तु। प्रथमः पाठः द्वादशं पृष्ठम्। सुभाषितानि तृतीयः विभागः। सुभाषितानि। प्रथमं सुभाषितम्। आत्मार्थं जीवलोकेऽस्मिन् को न जीवति मानवः। आत्मार्थं जीवलोकेऽस्मिन् को न जीवति मानवः। परं परोपकारार्थं यो जीवति स जीवति। परं परोपकारार्थं यो जीवति स जीवति। आत्मार्थं जीवलोकेऽस्मिन् को न जीवति मानवः। परं परोपकारार्थं यो जीवति स जीवति। आत्मार्थं जीवलोकेऽस्मिन् को न जीवति मानवः। परं परोपकारार्थं यो जीवति स जीवति। द्वितीयं सुभाषितम्। पिबन्ति नद्यः स्वयमेव नाम्भः। पिबन्ति नद्यः स्वयमेव नाम्भः। स्वयं न खादन्ति फलानि वृक्षाः। स्वयं न खादन्ति फलानि वृक्षाः। नादन्ति सस्यं खलु वारिवाहाः। नादन्ति सस्यं खलु वारिवाहाः। परोपकाराय सतां विभूतयः। परोपकाराय सतां विभूतयः। पिबन्ति नद्यः स्वयमेव नाम्भः। स्वयं न खादन्ति फलानि वृक्षाः। पिबन्ति नद्यः स्वयमेव नाम्भः। स्वयं न खादन्ति फलानि वृक्षाः। नादन्ति सस्यं खलु वारिवाहाः। परोपकाराय सतां विभूतयः। नादन्ति सस्यं खलु वारिवाहाः। परोपकाराय सतां विभूतयः। पिबन्ति नद्यः स्वयमेव नाम्भः। स्वयं न खादन्ति फलानि वृक्षाः। नादन्ति सस्यं खलु वारिवाहाः। परोपकाराय सतां विभूतयः। पिबन्ति नद्यः स्वयमेव नाम्भः। स्वयं न खादन्ति फलानि वृक्षाः। नादन्ति सस्यं खलु वारिवाहाः। परोपकाराय सतां विभूतयः। द्वितीयः पाठः षट्त्रिंशत्तमं पृष्ठं। तृतीयं सुभाषितम्। यदचेतनोऽपि पादैः स्पृष्टः प्रज्वलति सवितुरिनकान्तः। यदचेतनोऽपि पादैः स्पृष्टः प्रज्वलति सवितुरिनकान्तः। तत्तेजस्वी पुरुषः परकृतनिकृतिं कथं सहते। तत्तेजस्वी पुरुषः परकृतनिकृतिं कथं सहते। यदचेतनोऽपि पादैः स्पृष्टः
प्रज्वलति सवितुरिन कान्तः तत्तेजस्वी पुरुषः परकृतनिकृतिं कथं सहते यदचेतनोऽपि पादैस्पृष्टः प्रज्वलति सवितुरिन कान्तः तत्तेजस्वी पुरुषः परकृतनिकृतिं कथं सहते। चतुर्थं सुभाषितम्। अकृत्यं नैव कर्तव्यं प्राणत्यागेऽपि संस्थिते अकृत्यं नैव कर्तव्यं प्राणत्यागेऽपि संस्थिते न च कृत्यं परित्याज्यमेष धर्मः सनातनः न च कृत्यं परित्याज्यमेष धर्मः सनातनः अकृत्यं नैव कर्तव्यं प्राणत्यागेऽपि संस्थिते न च कृत्यं परित्याज्यमेष धर्मः सनातनः अकृत्यं नैव कर्तव्यं प्राणत्यागेऽपि संस्थिते न च कृत्यं परित्याज्यमेष धर्मः सनातनः। तृतीयः पाठः द्विषष्टितमं पृष्ठं पञ्चमं सुभाषितम्। सुजनो न याति विकृतिं परहितनिरतो विनाशकालेऽपि सुजनो न याति विकृतिं परहितनिरतो विनाशकालेऽपि छेदेऽपि चन्दनतरुः मुखं कुठारस्य छेदेऽपि चन्दनतरुः मुखं कुठारस्य सुजनो न याति विकृतिं परहितनिरतो विनाशकालेऽपि छेदेऽपि चन्दनतरुः मुखं कुठारस्य सुजनो न याति विकृतिं परहितनिरतो विनाशकालेऽपि छेदेऽपि चन्दनतरुः मुखं कुठारस्य। षष्ठं सुभाषितम्। साहित्यसङ्गीतकलाविहीनः साक्षात् पशुः पुच्छविषाणहीनः साहित्यसङ्गीतकलाविहीनः साक्षात् पशुः पुच्छविषाणहीनः तृणं न खादन्नपि जीवमानः तद्भागधेयं परमं पशूनाम् तृणं न खादन्नपि जीवमानः तद्भागधेयं परमं पशूनाम् साहित्यसङ्गीतकलाविहीनः साक्षात् पशुः पुच्छविषाणहीनः तृणं न खादन्नपि जीवमानः तद्भागधेयं परमं पशूनाम् साहित्यसङ्गीतकलाविहीनः साक्षात् पशुः पुच्छविषाणहीनः तृणं न खादन्नपि जीवमानः तद्भागधेयं परमं पशूनाम्। अस्मिन् श्लोके अन्तिमा पंक्तिः अस्ति तत्र जीवमानः अधिकं तद्भागधेयम् अत्र सन्धिः भवति जीवमानस्तद्भागधेयम् तत्र जीवमानस्तद्भागधेयम् इति उच्चारणम् आवश्यकम् अस्ति। पुस्तके कृपया
मुद्रणदोषः अस्ति इति चिन्तयित्वा सम्यक् लिखन्तु, तथा गायने अपि तथैव गायनं कुर्वन्तु। द्वितीया पङ्क्तिः। तृणं न खादन्नपि जीवमानस्तद्भागधेयं परमं पशूनाम्। तृणं न खादन्नपि जीवमानस्तद्भागधेयं परमं पशूनाम्। साहित्यसङ्गीतकलाविहीनः साक्षात् पशुः पुच्छविषाणहीनः। तृणं न खादन्नपि जीवमानस्तद्भागधेयं परमं पशूनाम्। साहित्यसङ्गीतकलाविहीनः साक्षात् पशुः पुच्छविषाणहीनः। तृणं न खादन्नपि जीवमानस्तद्भागधेयं परमं पशूनाम्। चतुर्थः पाठः। चतुरशीतिः तमं पृष्ठं, सप्तमं सुभाषितम्। गङ्गापापं शशीतापं दैन्यं कल्पतरुस्तथा। गङ्गापापं शशीतापं दैन्यं कल्पतरुस्तथा। पापं तापं च दैन्यं च घ्नन्ति सन्तो महाशयाः। पापं तापं च दैन्यं च घ्नन्ति सन्तो महाशयाः। गङ्गापापं शशीतापं दैन्यं कल्पतरुस्तथा। पापं तापं च दैन्यं च घ्नन्ति सन्तो महाशयाः। गङ्गापापं शशीतापं दैन्यं कल्पतरुस्तथा। पापं तापं च दैन्यं च घ्नन्ति सन्तो महाशयाः। अष्टमं सुभाषितम्। भीमं वनं भवति तस्य पुरं प्रधानम्। भीमं वनं भवति तस्य पुरं प्रधानम्। सर्वो जनः सुजनतामुपयाति तस्य। सर्वो जनः सुजनतामुपयाति तस्य। कृत्स्ना च भूर्भवति सन्निधिरत्नपूर्णा। कृत्स्ना च भूर्भवति सन्निधिरत्नपूर्णा। यस्यासि पूर्वसुकृतं विपुलं नरस्य। यस्यासि पूर्वसुकृतं विपुलं नरस्य। भीमं वनं भवति तस्य पुरं प्रधानम्। सर्वो जनः सुजनतामुपयाति तस्य। भीमं वनं भवति तस्य पुरं प्रधानम्। सर्वो जनः सुजनतामुपयाति तस्य। कृत्स्ना च भूर्भवति सन्निधिरत्नपूर्णा। यस्यासि पूर्वसुकृतं विपुलं नरस्य। कृत्स्ना च भूर्भवति सन्निधिरत्नपूर्णा। यस्यासि पूर्वसुकृतं विपुलं नरस्य। भीमं वनं भवति तस्य पुरं प्रधानम्। सर्वो जनः सुजनतामुपयाति तस्य। कृत्स्ना च भूर्भवति सन्निधिरत्नपूर्णा। यस्यासि पूर्वसुकृतं विपुलं नरस्य। भीमं वनं भवति तस्य पुरं प्रधानम्। सर्वो जनः सुजनतामुपयाति तस्य। कृत्स्ना च भूर्भवति सन्निधिरत्नपूर्णा। यस्यासि पूर्वसुकृतं विपुलं नरस्य।
पञ्चमः पाठः एकशताधिक-अष्टमं पृष्ठं नवमं सुभाषितम्। यथा धेनुसहस्रेषु वत्सो विन्दति मातरम्। यथा धेनुसहस्रेषु वत्सो विन्दति मातरम्। तथा पुरा कृतं कर्म कर्तारमनुगच्छति। तथा पुरा कृतं कर्म कर्तारमनुगच्छति। यथा धेनुसहस्रेषु वत्सो विन्दति मातरम्। तथा पुरा कृतं कर्म कर्तारमनुगच्छति। यथा धेनुसहस्रेषु वत्सो विन्दति मातरम्। तथा पुरा कृतं कर्म कर्तारमनुगच्छति। दशमं सुभाषितम्। मनसि वचसि काये पुण्यपीयूषपूर्णाः। मनसि वचसि काये पुण्यपीयूषपूर्णाः। त्रिभुवनमुपकार श्रेणिभिः प्रीणयन्तः। त्रिभुवनमुपकार श्रेणिभिः प्रीणयन्तः। परगुणपरमाणून् पर्वतीकृत्य नित्यम्। परगुणपरमाणून् पर्वतीकृत्य नित्यम्। निजहृदि विकसन्तः सन्ति सन्तः कियन्तः। निजहृदि विकसन्तः सन्ति सन्तः कियन्तः। मनसि वचसि काये पुण्यपीयूषपूर्णाः। त्रिभुवनमुपकार श्रेणिभिः प्रीणयन्तः। मनसि वचसि काये पुण्यपीयूषपूर्णाः। त्रिभुवनमुपकार श्रेणिभिः प्रीणयन्तः। परगुणपरमाणून् पर्वतीकृत्य नित्यम्। निजहृदि विकसन्तः सन्ति सन्तः कियन्तः। परगुणपरमाणून् पर्वतीकृत्य नित्यम्। निजहृदि विकसन्तः सन्ति सन्तः कियन्तः। मनसि वचसि काये पुण्यपीयूषपूर्णाः। त्रिभुवनमुपकार श्रेणिभिः प्रीणयन्तः। परगुणपरमाणून् पर्वतीकृत्य नित्यम्। निजहृदि विकसन्तः सन्ति सन्तः कियन्तः। मनसि वचसि काये पुण्यपीयूषपूर्णाः। त्रिभुवनमुपकार श्रेणिभिः प्रीणयन्तः। परगुणपरमाणून् पर्वतीकृत्य नित्यम्। निजहृदि विकसन्तः सन्ति सन्तः कियन्तः।